श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतन श्लोकः अत्र युष्माकं पुरतः। वास्तोष्पते नमस्तेस्तु भूषय्या निरतः प्रभो मद्गृहे धनधान्यादि समृद्धिं कुरु सर्वदा। एतस्य श्लोकस्य पदच्छेदं पश्यामः। वास्तोष्पते नमः ते अस्तु, नमस्ते अस्तु। भूषय्या निरतः प्रभो मद्गृहे धनधान्यादि, धनधान्य आदि समृद्धिं कुरु सर्वदा। इदानीम् अन्वयं पश्यामः। भूषय्या निरतः प्रभो वास्तोष्पते ते नमः अस्तु। सर्वदा मद्गृहे धनधान्यादि समृद्धिं कुरु। अत्र वास्तुपुरुषस्य प्रार्थना वर्तते। वास्तुपुरुषः अस्माकं गृहं रक्षति, यथा अस्माकं क्षेत्रं रक्षति क्षेत्रपालः, तथैव गृहरक्षकः अस्ति वास्तुपुरुषः। तस्य प्रार्थना अत्र अस्ति। भूषय्या निरतः हे प्रभो वास्तोष्पते। भूमिः एव शय्या, शयनमस्ति तस्य, तादृशः वास्तुपुरुषः अस्ति। हे प्रभो, हे भगवन् वास्तोष्पते, वास्तुपुरुष ते नमः अस्तु, तुभ्यं प्रणामः भवतु। सर्वदा सदापि मद्गृहे, मम गृहे यथा धनधान्यादि समृद्धिः भवति तथा त्वं कुरु। हे भगवन्, अहं गृहे, एतस्मिन् गृहे निवसामि। अस्मिन् गृहे आतिथ्यम्, अतिथिसत्कारं कर्तुम् एतद् गृहम् अहं निर्मितवान् अस्मि। अस्मिन् गृहे यथा अतिथयः आगत्य सन्तुष्टाः भवेयुः तथा मम कृते धनधान्यादि समृद्धिं भवान् अनुगृह्णातु इति अत्र प्रार्थना विद्यते। अयं श्लोकः अनुष्टुप् छन्दसि वर्तते। पुनरेकवारम् एनं श्लोकं गायामः। वास्तोष्पते नमस्तेस्तु भूषय्या निरतः प्रभो मद्गृहे धनधान्यादि समृद्धिं कुरु सर्वदा। एतस्य श्लोकस्य अभ्यासं कुर्वन्तु, कण्ठपाठं च कृत्वा गायन्तु। पुनः अन्यं श्लोकं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु। धन्यवादः।